जय बोलो चिंतामणि पारसनाथ भगवान की जय, शांतिनाथ भगवान की जय, महावीर भगवान की जय। ओम नमो अरिहंताणं नमो सिद्धाणं नमो आयर्याणं नमो ध्यायाणं नमो लोये सव्वसाहुणं। ओम नमः सिद्धेभ्यः, ओम नमः सिद्धेभ्यः, ओम नमः सिद्धेभ्यः। श्री वीतरागाय नमः। ओम नमो अर्हते भगवते श्रीमते श्री शांतिनाथ तीर्थंकराय द्वादश गण परिवेष्टाय शुक्ल ध्यान पवित्राय सर्वज्ञाय सोमवे सिद्धाय बुद्धाय परमात्मने परम सुखाय त्रैलोक्यमहि व्याप्ताय अनंत संसार चक्र परिमर्दनाय अनंत दर्शनाय अनंत ज्ञानाय अनंत वीर्याय अनंत सुखाय सिद्धाय बुद्धाय त्रैलोक्यवंशकराय सत्यज्ञानाय सत्यब्रह्मणे धरणेन्द्र फणामंडल मंडिताय ऋषारिका श्रावक श्राविका प्रमुख चतुर्संगोपसर्ग विनाशनाय घातकर्म विनाशनाय अघातकर्म विनाशनाय अपयमस्माकं चिंचिता बिन्मिंदा मृत्युं चिंचिता बिन्मिंदा अतिकामं चिंचिता बिन्मिंदा प्रतिकामं चिंचिता बिन्मिंदा क्रोधं चिंचिता बिन्मिंदा अग्निं चिंचिता बिन्मिंदा सर्वशत्रुं चिंचिता बिन्मिंदा सर्वोपसर्गं चिंचिता बिन्मिंदा सर्वविघ्नं चिंचिता बिन्मिंदा सर्वभयं चिंचिता बिन्मिंदा सर्वराजभयं चिंचिता बिन्मिंदा सर्वचोरभयं चिंचिता बिन्मिंदा सर्वदुष्टभयं चिंचिता बिन्मिंदा सर्वमृगभयं चिंचिता बिन्मिंदा सर्वमात्मचक्रभयं चिंचिता बिन्मिंदा सर्वपरमन्त्रं चिंचिता बिन्मिंदा सर्वशूलरोगं चिंचिता बिन्मिंदा सर्वक्षयरोगं चिंचिता बिन्मिंदा सर्वकुष्ठरोगं चिंचिता बिन्मिंदा सर्वक्रूररोगं चिंचिता बिन्मिंदा सर्वनरनारीं चिंचिता बिन्मिंदा सर्वगजमारीं चिंचिता बिन्मिंदा सर्वाशुमारीं चिंचिता बिन्मिंदा सर्वगोमारीं चिंचिता बिन्मिंदा सर्वमहिषमारीं चिंचिता बिन्मिंदा सर्वधान्यमारीं चिंचिता बिन्मिंदा सर्ववृक्षमारीं चिंचिता बिन्मिंदा सर्वगलमारीं चिंचिता बिन्मिंदा सर्वपत्रमारीं चिंचिता बिन्मिंदा सर्वपुष्पमारीं चिंचिता बिन्मिंदा सर्वफलमारीं चिंचिता बिन्मिंदा सर्वराष्ट्रमारीं चिंचिता बिन्मिंदा सर्वदेशमारीं चिंचिता बिन्मिंदा सर्वविषमारीं चिंचिता बिन्मिंदा सर्ववेतालशाकिनी भयं चिंचिता बिन्मिंदा सर्ववेदनीयां चिंचिता बिन्मिंदा सर्वमोहनीयां चिंचिता बिन्मिंदा सर्वकर्माष्टकं चिंचिता बिन्मिंदा। ओम सुदर्शन महाराज चक्र विक्रम तेजोबल शौर्य शांति कुरकुरो सर्वजनानंदनाम कुरकुरो सर्वभव्यानंदनाम कुरकुरो सर्वगोकुलानंदनाम कुरकुरो सर्वग्रामनगर खेट करवट मट्टंब पत्तन द्रोणमुख सर्वानंदनाम कुरकुरो सर्वलोकानंदनाम कुरकुरो सर्वदेशानंदनाम कुरकुरो सर्वयजमानानंदनाम कुरकुरो सर्वदुःखं दादा हण हण पच पच कुटकुट शीघ्रं शीघ्रं यत्सुखं त्रिषु लोकेषु व्याधिव्यसनवर्जितम् अभयं क्षेमारोग्यं स्वस्तिरस्तु विद्यते। अस्माकं शांतिधाराकर्ता श्रीमान जी महेंद्र कुमार जी मनीष कुमार जी चांदवाड़ समस्त चांदवाड़ परिवार हैदराबाद निवासी श्रीमान जी चिराग जी दीपक कुमार जी शाह समस्त शाह परिवार मातुर आंध्र प्रदेश निवासी श्री हरिहंत नाईक इंडस्ट्री मातुर गुंटूर निवासी श्रीमान जी विमल कुमार जी ऋषभ कुमार जी जैन शिवपुर मध्य प्रदेश निवासी श्रीमान जी समीर जी अनिभा जी प्रशांत जी पल्लवी जी समस्त कळमकर परिवार परभणी निवासी श्रीमान जी संजय कुमार जी निपुण जी गौरव जी मयंक जी समस्त पांड्या परिवार हैदराबाद निवासी श्रीमती सूरजबाई काला धर्मपत्नी श्री शंतुलाल जी काला डोरनकल की पुण्यस्मृति में शांतिधारा करता परिवार श्री मिलापचंद जी मुंज जी राजकुमार जी सुनीता जी मितेश जी सारिका जी जैन एग्जाम नमस्ते परी समस्त काला परिवार डोरनाकल अमेरिका निवासी कुलचाराम से अष्टापद बद्रीनाथ अहिंसा संस्कार पदयात्रा भारत गौरव साधना महोदधि आचार्य श्री 108 अंतर्मणा प्रसन्न सागर जी महाराज एवं सौम्य मूर्ति उपाध्याय श्री 108 पीयूष सागर जी महाराज सत्संग पदविहार निर्विघ्न संपन्न हेतु शांतिधारा पुण्यार्जक परिवार श्रीमान जी कन्हैयालाल जी धनराज जी शांतिलाल जी कांतिलाल जी मानतीलाल जी प्रकाश जी। पदमजी, मनोजजी, समस्त झांझरी परिवार, पुराणापूल, हैदराबाद, अमेरिका निवासी। ओम शिवमस्तु, तथास्तु, शांतिरस्तु, तथास्तु, तुष्टिरस्तु, तथास्तु, स्वस्तिरस्तु, तथास्तु। कुलगोत्रं धनधान्यं सदास्तु। चंद्रप्रभु वासुपूज्य मल्लिवर्धमान पुष्पदंत शीतल मुनीश्वर भीमनाथ पार्श्वनाथ इत्येभ्यो नमः। ॐ ह्रीं श्रीमन्तं भागवन्तं श्रीमार्गन्तं श्रीरघुनाथं श्रीदेशो भारतक्षेत्रे आर्यक्षेत्रे भारतदेशे तेलङ्गानाप्रान्ते तुकारामनामधेये मासे एकमासे फाल्गुनमासे शुक्लपक्षे तिथि तृतीया रविवासरे मुनिहारी कन्ना श्रावक सर्व सकल कर्माक्ष्यार्थ भगवान जी के मस्तक पर शुद्ध शांतिधारा अभिषेकम कुर्मिते स्वाहा। संपूजकानां परिपालनानां जलेन्द्र सामान्य प्रबोधनानां देशस्य राष्ट्रस्य पुरस्य राज्ञं करोतु शान्तिं भगवान् जिनेन्द्रं, करोतु शान्तिं भगवान् जिनेन्द्रं, करोतु शान्तिं भगवान् जिनेन्द्रं। जय बोलो चिंतामणि पार्श्वनाथ भगवान की जय, शांतिनाथ भगवान की जय। मम हृदय की बगिया में तव भवन की बहार आए, कर्मों की सेना भी पूजन से बग जाए। अनगर पद देना मिल।